सर्वदेवात्मको रुद्रः। सर्वे देवा शिवात्मका। रुद्रात् प्रवर्तते बीजं बीजयोनिर्जनार्दन। या रुद्रः स स्वयं ब्रह्मा। या ब्रह्मा स हुताशनः। ब्रह्म विष्णु मया रुद्र। अग्निशोमात्मकं जगत्। सर्वदेवात्मको रुद्रः। सर्वे देवा शिवात्मका। रुद्रात् प्रवर्तते बीजं बीजयोनिर्जनार्दन। या रुद्रः स स्वयं ब्रह्मा। या ब्रह्मा स हुताशनः। ब्रह्म विष्णु मया रुद्र। अग्निशोमात्मकं जगत्। नमः शंभवाय च मयोभवाय च नमः शंकराय च। मयस्कराय च नमः शिवाय च शिवतराय च। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर। ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदा शिवोय। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। अघोरेभ्योऽथ घोरभ्यो घोर घोरतरभ्यः सर्वभ्यः सर्वसर्वभ्यो नमस्ते अस्तु रुद्ररूपभ्यः। वामदेवाय नमो। ज्येष्ठाराय नमः। श्रेष्ठाराय नमो। रुद्राय नमः। कालाय नमः। कालविकरणाय नमो। बलविकरणाय नमः। बलाय नमो। बलप्रथमनाथाय नमः। सर्वभूतदमनाय नमो। मनोन्मनाय नमः। सद्यो जातं प्रपद्यामि। सद्यो जाताय वै नमो नमः। भवे भवे नाति भवे। भवस्व मां भवोद्भवाय नमः। नमो सायं नमो प्रातर्नमो रात्र्या नमो दिवा। भवाय च शर्वाय चाबाभ्यां करं नमः। यक्षनिस्रवसितं वेद यो वेदभ्योऽखिलं जगत्। नमः तमहं वन्दे विद्यातीर्थमहेश्वरम्। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। सर्वो वै रुद्रास्तस्मै रुद्राय नमो अस्तु। पुरुषो वै रुद्रः सन्महो नमो नमः। विश्वाभूतं भुवनं चित्रं बहुधा जातं जायमानं च यता। सर्वो हयेष रुद्रस्तस्मै रुद्राय नमो अस्तु। जय देव जगन्नाथ। जय शंकर शाश्वत। जय सर्वासुराध्यक्ष। जय सर्वसुरार्चित। जय सर्वगुणातीत। जय सर्ववरप्रद। जय नित्य निराधार। जय विश्वम्भराव्यय। जय विश्वकवन्देश। जय नागेन्द्र भूषण। जय गौरीपते शंभो। जय चंद्रार्ध शेखर। जय कोट्यर्क संकाश। जयानंत गुणाश्रय। जय भद्र विरूपाक्ष। जया चिंत्य निरंजन। जय कृपा सिंधु। जय भक्तार्ति भंजन। जय दुस्तर संसार। सागर तारण प्रभो। प्रसीद मे महादेवा। संसारार्तस्य खिद्यतः। सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर। महादारिद्र्यमग्नश्च। महापापहतस्य च। महाशोकविनिष्टस्य। महारोगातुरस्य च। ऋणभारपरित्यस्य। दह्यमानस्य कर्मभिः। ग्रहे प्रपीड्यमानस्य। प्रसीद मम शंकर। दरिद्रं प्रार्थयेदं देवं प्रदोषे गिरिजापतिम्। अर्थाढ्यो वात राजा। वा प्रार्थयेद देवमीश्वरम्। दीर्घमायुः सदारोग्यम्। कोशवृद्धिर्बलोन्नतिः। ममास्तु नित्यमानन्दः। प्रसादात्तव शङ्कर। शत्रवः संक्षयं यान्तु। प्रसीदन्तु मम प्रजा। नश्यन्तु दशवो राष्ट्रे। जनाः सन्तु निरापदा। दुर्भिक्षमारे सन्तापः। शमं यान्तु महीतले। सर्वसस्य समृद्धिश्च। भूयात् सुखमया दिशा। एवमाराधयेद देवम्। पूजान्ते गिरिजापतिम्। ब्राह्मणान् भोजयेत्। पश्चाद्दक्षिणाभिश्च पूजयेत्। सर्वपापक्षयकरी। सर्वरोगनिवारिणी। शिवपूजा मया ख्याता। सर्वाभीष्टफलप्रदा। कृपा ललितवीक्षणम्। स्मितमनोजवक्राम्बुजम्। शशाङ्ककल्योज्ज्वलम्। शमितघोरतापत्रयम्। करोतु किमपि स्फुरत् परम्। सौख्य सच्चिद्वपुर्धराधर। सुताभुजोद्वलयितम्। महो मङ्गलम्। कृपा ललितवीक्षणम्। स्मितमनोजवक्राम्बुजम्। शशाङ्ककल्योज्ज्वलम्। शमितघोरतापत्रयम् करोतु किमपि स्फुरात् परम्। सौख्य सच्चिद्वपुर्धराधर सुताभुजोद्वलयितम् महो मङ्गलम्। कृपाललितवीक्षणम् स्मितमनोजवक्राम्बुजम् शशाङ्ककल्योज्ज्वलम् शमितघोरतापत्रयम् करोतु किमपि स्फुरात् परम्। सौख्य सच्चिद्वपुर्धराधर सुताभुजोद्वलयितम् महो मङ्गलम्। कृपाललितवीक्षणम् स्मितमनोजवक्राम्बुजम् शशाङ्ककल्योज्ज्वलम् शमितघोरतापत्रयम् करोतु किमपि स्फुरात् परम्। सौख्य सच्चिद्वपुर्धराधर सुताभुजोद्वलयितम् महो मङ्गलम्। नमस्तंगशिरश्चुम्बी चंद्रचामरचारवे त्रैलोक्यनगरारंभ मूलस्तंभाय शंभवे चंद्राननार्धदेहाय। चन्द्रांशुसितमूर्तये। चन्द्रार्कानलनेत्राय चन्द्रार्धशिरसे नमः। नमस्तङ्गशिरश्चुम्बी चन्द्रचामरचारवे। त्रैलोक्यनगरारम्भ मूलस्तम्भाय शम्भवे। चन्द्राननार्धदेहाय चन्द्रांशुसितमूर्तये। चन्द्रार्कानलनेत्राय चन्द्रार्धशिरसे नमः। नमस्तङ्गशिरश्चुम्बी चन्द्रचामरचारवे। त्रैलोक्यनगरारम्भ मूलस्तम्भाय शम्भवे। चन्द्राननार्धदेहाय चन्द्रांशुसितमूर्तये। चन्द्रार्कानलनेत्राय चन्द्रार्धशिरसे नमः। चन्द्रं वैका कायाजं कर्मगं श्रवणनजं वा मनामं वेदपरामहम् विहितं विहितां विये सरमेटमेटाट शासवजे जय करुणापदे श्री महादेव शंभो। करारचन्द्रं वैका कायाजं कर्मगं श्रवणनजं वा मनामं वेदपरामहम् विहितं विहितां विये सरमेटमेटाट शासवजे जय करुणापदे श्री महादेव शंभो। करारचन्द्रं चन्द्रं वैका कायाजं कर्मगं वी श्रवणनजं वा मनामं वैदपरामहं विहितं विहितां विये सरमेट मेटाट शासव जय जय करुणाबधे। श्री महादेव शंभो। मनोबुद्ध्यहंकार चित्तानि नाहं न च श्रोत्र जिह्वे न च घ्राण नेत्रे न च यम भूमिर्न तेजो न वायो चिदानन्दरूप शिवोऽहं शिवोऽहं। न च प्राणसंज्ञो न वै पञ्चवायु न वा सप्तधातु न वा पञ्चकोश न वाक्पाणिपादं न चौपस्तपायु चिदानन्दरूप शिवोऽहं शिवोऽहं। न मे द्वेषरागो न मे लोभमोहो मदो नैव मे नैव मत्सरभावः न धर्मो न चार्थो न कामो न मोक्षः चिदानन्दरूपः शिवोऽहं शिवोऽहं। न पुण्या न पापं न सौख्या न दुःखं न मंत्रो न तीर्थ न वेदा न यज्ञ अहं भोजनं नैव भोज्यं न भोक्ता चिदानन्दरूपः शिवोऽहं शिवोऽहं। न मे मृत्युशंका न जातिभेदः पिता नैव मे नैव माता न जन्म न बन्धु न मित्रं गुरुर्नैव शिष्यः चिदानन्दरूप शिवोऽहं शिवोऽहं। अहं निर्विकल्पो निराकाररूपः विभुर्व्याप्त सर्वत्र सर्वेन्द्रियाणां सदा मे समत्वं न मुक्तिर्न बन्धः चिदानन्दरूप शिवोऽहं शिवोऽहं। महिम्नः पारं ते परमविदुषा यद्य सदृशे स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः। अथावाच्यः सर्वं स्वमतिपरिणामावधि गृणन। ममापेश स्तोत्रे हर। निरपवादः परिकरः अतीतः पन्थानं तव च महिमा वाङ्मनसया रतद्व्यावृत्त्यायां चकितमभिधत्ते श्रुतिरपि सकश स्तोतव्यः कतिविधगुणः कस्य विषयः। पदे त्वर्वाचीने पतति न मनः कस्य न वचः। मधुस्फीता वाचः परममृतं निर्मितवता तव ब्रह्मण किं वागपि सुरगुरुर्विस्मय पदं मम त्वेतां वाणीं गुणकथन पुण्येन भवतः पुनामीत्यर्थेऽस्मिन् पुरमथन बुद्धिर्व्यवसिता। तव ऐश्वर्यं यत्नाद यदुपरि विरिञ्च हरिरथः परिच्छेतुं याता वनल मनलस्कन्ध वपुषः। ततो भक्ति श्रद्धा भरगुरु गुरुनाभ्यां गिरिशयत स्वयं तस्थे ताभ्यां तव किमनुवृत्तिर्न फलति। किमेह किं कायः स खलु किमुपायस्त्रिभुवनम् किमाधारो धाता सृजति किमुपादान इति च। अतर्केश्वर्य त्वयन्नवा सरदुस्थो हतधियः कुतर्कोऽयं काशिञ्चन्मुख रयति मोहाय जगतः। अजन्मानो लोकः किमवया ववन्तोऽपि जगता मधिष्ठातारं किम भवविधिर नादृत्य भवति। अनीशो वा कुर्याद भुवन जनने कः परिकर। यतो मान्दास्त्वां प्रत्यमरवर संशयरत इमे। तत्र हि सांख्यं योगः। पशुपतिमतं वैष्णवमिति। प्रभिन्ने प्रस्थाने पर मिदमदः पथ्यमिति च। रुचीनां वैचित्र्याद्रोजो कुटिल नानापत जोषा नृणामेको गम्यस्त्वमसि पयसामर्णव इव। महोक्षः खटवाङ्गं परशुरजिनं भस्म फणिनः कपालं चेत्य तव वरद तन्त्रोपकरणं। सुरास्तां तां वृद्धिं दधति च भवद्भ्रू प्रणिहिताम्। नहि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति। विषयमृगतृष्णा भ्रमयति। ध्रुवं कश्चित् सर्वं सकलं परस्वध्रुवमिदं परो द्रव्याध्रुव्यं जगति गदति वस्तविषय। समस्ते पेतस्मिन् पुरमथन तैर्विस्मितैव। स्तुवञ्जिर्हेमि त्वां न खलु ननु धृष्टा मुखरता। तवैश्वर्यं यत्नादयदुपरि विरिञ्च हरिरथः। परिच्छेतुं याता वनल मणलस्कन्ध वपुषः। ततो भक्ति श्रद्धा भरगुरु गुरुनाभ्यां गिरिशायत। स्वयं तस्थे ताभ्यां तव किमनुवृत्तिर्न फलति। अयत्नादापाद्य त्रिभुवनं वैरव्यतिकरं दशाशो यदबाहूनभृत रणकण्डूपरवशान। शिरः पद्मश्रेणी रचितं चरणाम्भोरु हबल हैं। स्थिरायास्तवद्भक्ते स्त्रिपुरहर। विस्फूर्जितमिदम्। अमुसत्वत्सेवा समाधिगतम् सारं भुजवनम्। बलात् कैलासेऽपि त्वदं दिवसतो विक्रमयतः। अलभ्या पाताले प्यलस चलितांगुष्ठ शिरसि। प्रतिष्ठा त्वया सिद्ध ध्रुवमुपचितो मुह्यति खलः। यद्रुद्धिं सूत्रां न वरद परमोच्चारपे सति। मदश्चक्रे बाणः परिजन विधेयस्त्रिभुवनः। न तच्चित्रं तस्मिन् वरिवसि तरि त्वच्चरणयो। अर्णकश्चाप्युन्नताय भवति शिरस्त्वय्यवनतिः। अकाण्ड ब्रह्माण्ड क्षय चकित देवासुरकृपा विदेशासिद्ध स्त्री नयन विषम संहृतवतः। सकल्माषः कंठे तव न कुरुते न श्रियमहो। विकारोऽपि श्लाघ्यो भुवन भयभंग व्यसनिनः। असिद्धार्थान् नैव क्वचिदपि सदेवासुरनरे। निर्वर्तन्ते नित्यं जगति जैनो यस्य विशिखः। सपश्यन्नीश त्वमितर सुरसाधारणं भूत। स्मरः स्मर्तव्यात्मा नहि वशिषुपत्यः परिभवः। महीपादाघाताद् व्रजति सहसा संशयपदम्। पदं विष्णोर्भ्राम्याद्भुज परिघरुग्नग्रहगणम्। महुर्दर्दोहस्थ्यं यात निभृतजटा ताडिततटा। जगद्रक्षाय त्वयं नटसि ननु वामैव विभुता। वियद्व्यापी तारागण गुणित फेनोद्गमरुचे। प्रवाहो वाराम्य पृषत। लघुदृष्टः शिरसि ते जगद्विपाकारं जलधि वलयं तेन कृतमे। तन्यन्नैवोन्ययं धृतमहिमा दिव्यं तव वपुः। रथः क्षोणीयन्ता शत धृतिर्गेन्द्रो धनुरथो रथांगे चंद्रार्को रथचरणपाणिः शरैति। दिदक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधि अर्विधयः क्रीडन्त्यो न खलु परतन्त्रा प्रभुधियः। हरिस्ते सहस्रं कमल बलिमाधाय पदया हर्यद्य कोन तस्मिन् निज मुदहरन्नेत्र कमलम्। गतो भक्त्योद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणां रक्षाय त्रिपुरहर जागर्ते जगता। क्रत सुप्त जाग्रत्वमसि फलयोगे क्रतुमतां क्व कर्म प्रध्वस्तं फलति पुरुषाराधनामृते। अतस्त्वां सम्प्रेक्ष्य क्रतुषु फलदान प्रतिभुवम् श्रुतो श्रद्धां बदध्वा दृढपरिकरः कर्मसु जनः। क्रिया दक्षो दक्षः क्रतुपतिरधीशस्तनुभृता मशिनामार्त्विज्यं शरणद सदस्याः सुरगणः। क्रतुभ्रेषस्त्वतः क्रतुफल विधान व्यसनिनो ध्रुवं कर्तृः श्रद्धा विधुर विचाराय हे मखः। प्रजानाथं नाथ प्रसभं भीकं स्वां दुहितरं गतं रोहिद्भुतां रिरमा यूषुम्रश्च वपुषा। धनुष्पाणेर्यातं दिवमपि। सपात्राकृतममुं त्रसन्तं त्यद्यापि त्यजति। न मृगव्याधरभसः स्वलावण्याशं साधृत धनुषमहनाय तृणवत। पुरः प्लुष्टं दृष्टवान् पुरमथन पुष्पायुधमपि। यदि स्त्रैणं देवी यमनिरतदेहार्धघटना। दवयति त्वामद्धाबत वरदमुग्धा इव तयः। श्मशानेष्वा क्रीडा स्मृहर पिशाचाः सहचरा। श्चिता भस्मालेपः स्त्रगपिण्डकरोटे परिकरः। अमंगल्यं शीलं तव भवतु नामेवमखिलं। तथापि स्मृतर्नाम वरद परमं मंगलमसे। मनप्रत्यक्चित्ते समिधं वधायात मरुतः। प्रहृष्यद्रोमाणः प्रमदं सलिलोत्सङ्गीतदृश्यः। यदा लोक्याह्लादं ह्रद इव निमज्जामृतमये। ददत्यन्तस्तस्त्वां किमपि यमिनस्तत किल भवान्। त्वमर्कस्त्वं स्वमस्त्वमसि पवनस्त्वं हुतवः। त्वमापस्त्वं यमत्वमु धरणिरात्मा त्वमिति च। परिच्छिन्नामेवं त्वयि परिणता बिभ्रतु गिरम्। न विद्मस्तत्त्वं वयमिह तु यत्त्वं न भवसि। त्रयीं तिस्रो वृत्तिस्त्रिभुवन मथो त्रिनपि सुरा। नकाराद्यैर्वर्णस्त्री भिरभिदधत तीर्ण विकृति। तुरीयं ते धामध्वनि भिरवरुन्धानमनुभिः। समस्तं व्यस्तं त्वं शरणदा गृणात्योमिति पदम्। भवः शर्वो रुद्रः पशुपति रथो ग्रह सह महान्। तथा भीमेशानविति यदभिधानाष्टकमिदम्। अम्योस्मिन प्रत्येकं प्रविचरति देवश्रुतिरपि। प्रियायास्मै धाम्ने प्रविहित नमश्चोऽस्मि भवते। नमो निर्दिष्टाय प्रियदव दविष्ठाय च नमो। नमः चोदिष्ठाय स्मरहर महिष्ठाय च नमः। नमो वर्षिष्ठाय त्रिनयन यविष्ठाय च नमः। नमः सर्वस्मै ते तदिद मिति शर्वाय च नमः। बहुलरजसे विश्वोत्पत्तौ भवाय नमो नमः। प्रबलतमसे तत्संहारे हराय नमो नमः। जनसुखकृते सत्वोद्रिक्तौ मृडाय नमो नमः। प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः। कृशपरिणति चेतः क्लेश वशं क्व चेदं क्व च तव गुण शिमोलङ्घिनी शश्वद्रुद्धिः। इति चकितममन्दीकृत्य मां भक्तिराधात् वरदचरणयोस्ते वाक्य पुष्पोपहारम्। असितगिरिसमं शात् कज्जलं सिन्धुपात्रे सुरतरुवरशाखा लेखनी पत्रमुर्वे लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीश पारं न याति। असुरसुर मुनीन्द्रैर रचितस्येन्दुमौले अर्ग्रथितगुणमहिम्नो निर्गुणस्यैश्वरस्य सकलगणवरिष्ठः पुष्पदन्ताभिधान। रुचिरमलघुवृत्तः। स्तोत्रमेतच्चकार। अहर हर नवद्यां धूर्जटे स्तोत्रमेतत्। पठति परम भक्त्या शुद्धचित्तः पुमानयः स भवति शिवलोके रुद्रतुल्यस्तथात्र। प्रचुरतरधनायुः पुत्रवान् कीर्तिमांश्च। महेशान्ना परो देवो महिम्नो नापरा स्तुतिः। आघोरान्ना परो मंत्रो नास्ति तत्त्वं गुरोः परमा। दीक्षा दानं तपस्तीर्थं ज्ञानं यागादिकः क्रियाः। महिम्नस्तव पाठस्य कलां नार्हन्तीं षोडशीं। कुसुमदशन नामा सर्वगन्धर्वराजः। शिशु शशिधर मौले अर्देवदेवस्य दासः। स खलु निज महिम्नो भ्रष्टयवाश्च रोषात्। स्तवनमिदमकार्षीद दिव्य दिव्यं महिम्नः। सुरवर मुनिजन पूज्यां स्वर्गमोक्षैकहेतुं। पठति यदि मनुष्यः प्राञ्जलिर्नान्यचेतः। व्रजति शिव समीपं किन्नरः स्तूयमानः। स्तवनमिदममोघं पुष्पदन्तप्रणीतम्। असमाप्तमिदं स्तोत्रम् पुण्यं गन्धर्वभाषितम्। अनोप्यमं मनोहारी शिवमीश्वर वर्णनम्। इत्येषा वाङ्मयी पूजा श्रीमच्छंकर पादयोः अर्पिता तेन देवेशः प्रीयतां मे सदाशिवः। तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर। यादृशोऽसि महादेव। तादृशाय नमो नमः। एककालं द्विकालं वा त्रिकालं यः पठेन्नरः सर्वपापविनिर्मुक्तः शिवलोके महीयते। श्री पुष्पदंत मुख पंकज निर्गतेन स्तोत्रेण किल्बिषहरेण हरप्रियेण कंठस्थितेन पठितेन समाहितेन सुप्रणीतो भवति। भूतपतिर्महेशः।